विश्वानरः प्रविशत्यतिथिर्ब्राह्मणो गृहान् तस्यैताहुं शान्तिं कुर्वन्ति हरवैव स्वतोदगम्। तिस्रो रात्रीर्यदवाचि गृहे मे अनश्नन् ब्रह्मन् अतिथिर्नमस्यः नमस्तेऽस्तु ब्रह्मन् स्वस्तिभिस्तु तस्मात् प्रतित्रीन्वरान् वृणीष्व। शान्तसङ्कल्पः सुमनायता स्याद्वीतमन्युर्गौतमो तथास्तु सत्त्वमग्निगुं स्वर्गमध्येषु मृत्यो प्रब्रूहितगं यद्दधानाय मह्यं ततास्तु। येयं प्रेते विचिकित्सा मनुष्ये अस्तीत्येके नायमस्तीति चैके एतद्विद्या मनुशिष्टत्वयागं वराणामेष वरस्तृतीयः। नचिकेतो मरणं मानुप्राचीः अन्यवरं वृणीष्व। नान्यो वरस्तुल्य एतस्य कश्चित् शतायुषः पुत्रपौत्रान् वृणीष्व। बहून् पशून् हस्ति हिरण्यमश्वान् भूमेर्महदायतनं वृणीष्व। स्वयं च जीव शरदो यावदिच्छसि। न वित्तेन तर्पणीयो मनुष्यो लप्स्यामहे वित्तमद्राक्ष्म चेत्वा जीविष्यामो यावदीशिष्यसि त्वं वरस्तु मे वरणीयस एव। नैषा तर्केण मतिरापदेया प्रोक्तान्येनैव सुज्ञानाय प्रेष्ठा। यां त्वमापः सत्यधृतिर्बतासि तादृन्नो भूया नचिकेतः प्रष्टा। अर्थशून्य अघोषणा अर्थशून्य मृत्युम् न तत्र परमार्थतो नचिकेताः नापि यमधर्मः। किमर्थं तयोर् सान्निध्यम् अपेक्षितम्? नचिकेतसो निर्धारः श्रद्धा साधनं सर्वमिदमद्यापि न करणीयम्। प्रज्ञान गोविन्द भगवत्पादानां दर्शनार्थं निर्गमिष्यामि। अपि मे मातरम् अन्वेक्षसे? शङ्कर, मातरमनापृच्छ। कथमेवं भविष्यति? मातरमापृच्छ अनुगृहीतो गमिष्यामि। एवं कते वत्स उत्तरक्रियामि कः करिष्यति? अहं करिष्यामि।
papa maltul nai. Mega mara devar sixa curiare. Bale calu bale. Bale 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 Chahime ko bhavan ugra rupa namostu te deva vara prasida vijnatu michhami bhavam tamadyam nahi prajanami tava pravruttim. Oh, yeah, parbale, parbale!